श्रीराघवेन्द्राय नमः। गुरुराजाष्टाक्षरं स्यात् महापातकनाशनम्। एकैकमक्षरं चात्र सर्वकामार्थसिद्धिम्। रकारोच्चारणमात्रेण रोगः निर्नसंशयः। घकारेण बलं पुष्टिः आयुः तेजश्च वर्धते। बकारेणात्र लभते वाञ्छितार्थान् संशयः। द्रकारेण घराशिस्तो द्राव्यते धृतमेव हि। यकारेण यमाद्बाधो वार्यते नात्र संशयः। नकारेण नरेन्द्राणां पदमाप्नोति मानवः। मकारेणैव महेन्द्रमैश्वर्यं याति मानवः। गुरोर्नाम्नाश्च महात्म्यम् अपूर्वं परमाद्भुतम्। तन्नामस्मरणादेव सर्वाभीष्टप्रसीद्यते। तस्मान्नित्यं पठेद्भक्त्या गुरुपादरतः सदा। श्रीराघवेन्द्राय नमः इत्या अष्टाक्षरमन्त्रतः सर्वान् कामान् व्याप्नोति नात्र कार्यविचारणाः। अष्टोत्तरशतावृत्तिं स्तोत्रस्यास्य करोति यः तस्य सर्वार्थसिद्धिः स्यात् गुरुराज प्रसादतः। एतदष्टाक्षरस्यात्र महात्म्यं वेति कः पुमान्। पठनादेव सर्वार्थसिद्धिर्भवति नान्यथा। स्वामिना राघवेन्द्राख्या गुरुपादाब्जसेविना कृतमष्टाक्षरस्तोत्रं गुरुप्रीतिकरं शुभम्। इति श्री गुरुजगन्नाथदासार्य विरचित श्रीराघवेन्द्र अष्टाक्षरस्तोत्रं सम्पूर्णम्।